ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः। ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः। ततः श्वेतैर्हयैर्युक्ते ततः श्वेतैर्हयैर्युक्ते ततः श्वेतैर्हयैर्युक्ते श्वेतैर् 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 हयैर् हयैर्युक्ते हयैर्युक्ते हयैर् हयैर्युक्ते श्वेतैर्हयैर्युक्ते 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 ततः श्वेतैर्हयैर्युक्ते ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ महति स्यन्दने स्थितौ महति स्यन्दने स्थितौ महति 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 स्यन्दने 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 स्थितौ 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 महति स्यन्दने स्थितौ महति स्यन्दने स्थितौ महति स्यन्दने स्थितौ ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव माधवः पाण्डवश्चैव माधवः पाण्डवश्चैव माधव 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 पाण्डवश्चैव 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 माधवः पाण्डवश्चैव माधवः पाण्डवश्चैव माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः दिव्यौ शङ्खौ प्रदध्मतुः दिव्यौ शङ्खौ प्रदध्मतुः दिव्यौ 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 शङ्खौ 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 प्रदध्मतुः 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 दिव्यौ शङ्खौ प्रदध्मतुः दिव्यौ शङ्खौ प्रदध्मतुः माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः।